लक्ष्मीस्तोत्रं सर्वसौभाग्यरूपा त्वं सर्वसम्पत्स्वरूपिणी सर्वकल्याणरूपा त्वं महालक्ष्मी नमोऽस्तु ते जनश्रीस्त्वं वनश्रीस्त्वं मङ्गलश्री स्वभावतः ब्रह्मश्रीश्च मोक्षश्रीश्च महालक्ष्मी नमोऽस्तु ते शान्ति तुष्टिस्तथा पुष्टिर्मेधाकीर्तिश्च सन्मतिः देवी सम्पत्स्वरूपा त्वं महालक्ष्मी नमोस्तु ते मोक्षसाधनसम्पत्तिरायुरारोग्यसंस्तुतिः सर्वैश्वर्यस्वरूपा त्वं महालक्ष्मी नमोऽस्तु ते भक्तियोगा ब्रह्मनिष्ठा त्वमेवैकाखिलेश्वरी तदैव ब्रह्मरूपा च महालक्ष्मी नमोस्तु ते सच्चिदानन्दरूपा त्वं जगन्माता जगत्पिता विष्णुब्रह्ममहेशास्त्वं महालक्ष्मी नमोस्तु ते यतो हि जायते विश्वं यतश्च परिपाल्यते यस्मिन् संलीयते यन्ते महालक्ष्मी नमोस्तु ते यत्किञ्चित् सुष्ठुजातन्यस्किञ्चित् शुभं सुखं तदेवैकात्मरूपेण महालक्ष्मी नमोस्तु ते वेदस्मृतिसदाचार आत्मतुष्टिर्गुरो कृपा सर्वपास्य स्वरूपा त्वं महालक्ष्मी नमोस्तु ते वशमेवाद्वयं ब्रह्म नित्यानन्दैकमात्रतः वेदबुद्धिमपास्येवं महालक्ष्मी नमोऽस्तु ते इति श्री महालक्ष्मी महालक्ष्मीस्तोत्रं सम्पूर्णम्